ಎಲ್ರಿಗೂ ನಮಸ್ಕಾರ. ಇವತ್ತು ಅಧಿಕ ಮಾಸದ ಕೊನೆಯ ಏಕಾದಶಿ. ಈ ಏಕಾದಶಿಯಂದು ಶುಭಯೋಗಗಳಾದ ಸೌಭಾಗ್ಯ ಯೋಗ ಮತ್ತು ಶೋಭಾನ ಯೋಗಗಳ ಸಂಯೋಗವಾಗಿದೆ. ಈ ದಿನ ನಾವು ಶ್ರೀರಾಮದೇವರ ಒಂದು ಶಕ್ತಿಶಾಲಿ ಮಂತ್ರವನ್ನು ಕೇಳುವ. ಈ ಮಂತ್ರವನ್ನು ಶ್ರೀರಾಮದೇವರ ಭಕ್ತರಾದ ಜಟಾಯು ಅವರು ಬರೆದಿರುವುದು. ಈ ಮಂತ್ರವನ್ನು ಭಕ್ತಿಯಿಂದ ಇವತ್ತು ವ್ರತಾಚರಣೆ ಮಾಡಿ ಕೇಳಿದ್ರೆ ಉತ್ತಮ. ವ್ರತಾಚರಣೆ ಮಾಡ್ಲಿಕ್ಕಾಗದಿದ್ದವರು ಇವತ್ತು ಈ ಮಂತ್ರವನ್ನು ನಂಬಿಕೆ ಮತ್ತು ಭಕ್ತಿಯಿಂದ ಆದಷ್ಟು ಹೆಚ್ಚು ಸರ್ತಿ ಕೇಳಿ. ಈ ಮಂತ್ರದಿಂದ ಸಿಗುವ ಫಲಗಳು ಏನೇನಂದ್ರೆ, ಸೌಭಾಗ್ಯ, ಸಂಪತ್ತು ಮತ್ತು ವ್ಯಾಪಾರದಲ್ಲಿ ವೃದ್ಧಿಯಾಗುತ್ತದೆ. ಪಾಪಗಳು ನಷ್ಟವಾಗಿ ಅಧಿಕ ಪುಣ್ಯ ಫಲಪ್ರಾಪ್ತಿಯಾಗುತ್ತದೆ. ಆಧ್ಯಾತ್ಮಿಕ ಜ್ಞಾನ ವೃದ್ಧಿಯಾಗುತ್ತದೆ. ಸೋಲು ಅನುಭವಿಸುವ ಸ್ಥಿತಿ ಬರುವುದಿಲ್ಲ. ದುಷ್ಟಶಕ್ತಿ ನಾಶವಾಗುತ್ತದೆ. ಸಕಲ ಸಾಂಸಾರಿಕ ಸುಖ ಪ್ರಾಪ್ತಿಯಾಗುತ್ತದೆ. ಸಾಲದ ಸಮಸ್ಯೆ ದೂರವಾಗುತ್ತದೆ ಮತ್ತು ಕೀರ್ತಿ ಲಭಿಸುತ್ತದೆ. ನಾನು ಫಲಗಳನ್ನು ಹೇಳುವಾಗ ಪಾಪ ನಷ್ಟವಾಗಿ ಅಪಾರ ಪುಣ್ಯ ಪ್ರಾಪ್ತಿಯಾಗ್ತದೆ ಅಂತ ಹೇಳಿದೆ. ಪಾಪಗಳು ಹೇಗೆ ನಾಶವಾಗ್ತದೆ ಅನ್ನುವುದಕ್ಕೆ ಒಂದು ಉದಾಹರಣೆ ಇದೆ. ಅದೇನಂದ್ರೆ, ಹೇಗೆ ಒಂದು ರಾಶಿ ಹತ್ತಿಗೆ ಒಂದು ಸಣ್ಣ ಬೆಂಕಿಯ ಕಿಡಿತಾಗಿದ್ರೂ ಆ ಇಡೀ ರಾಶಿ ಹತ್ತಿ ಸುಟ್ಟು ಹೋಗ್ತದೋ, ಅದೇ ರೀತಿ ಈ ಏಕಾದಶಿಯ ವ್ರತಾಚರಣೆಯು ಎಲ್ಲ ಪಾಪಗಳನ್ನು ನಾಶ ಮಾಡ್ತದೆ. ಅಧಿಕ ಪುಣ್ಯ ಫಲದ ಬಗ್ಗೆ ಹೇಳುವುದಾದ್ರೆ, ಈ ಏಕಾದಶಿಯ ವ್ರತಾಚರಣೆಯಿಂದ 1000 ಗೋದಾನ ಮಾಡಿದಷ್ಟೇ ಪುಣ್ಯ ಫಲ ಪ್ರಾಪ್ತಿಯಾಗ್ತದೆ. ಹಿಂದಿನ ವಿಡಿಯೋದಲ್ಲಿ ನಾನು ಕೇಳಿದ ಪ್ರಶ್ನೆ ಇದು, ಅಧಿಕ ಮಾಸದ ಎಷ್ಟನೇ ಸೋಮವಾರ ಎಂದು. ಈ ಪ್ರಶ್ನೆಗೆ ಸರಿಯುತ್ತರ ಡಿ, ನಾಲ್ಕನೇ ಸೋಮವಾರ. ಸರಿಯುತ್ತರ ಕೊಟ್ಟವರಲ್ಲಿ ಒಬ್ಬರ ಹೆಸರು ಅನ್ನಪೂರ್ಣ ನಾಲ್ವಾಡ್. ಅನ್ನಪೂರ್ಣ ಅವರೇ, ಭಕ್ತಿ ಮಾಡುವುದನ್ನು ಬಿಡ್ಬೇಡಿ ಅಂತ ಹೇಳ್ತಾ ಇವತ್ತಿನ ಪ್ರಶ್ನೆಯನ್ನು ನೋಡುವ. ಶ್ರೀರಾಮದೇವರ ಪೂರ್ತಿ ಹೆಸರೇನು? A Shriram, B Sriramachandra, C Shriram Surya, D Shriram Indra. ಈ ಪ್ರಶ್ನೆಗೆ ಸರಿಯುತ್ತರ ಕೊಟ್ಟವರಲ್ಲಿ ಒಬ್ಬರ ಹೆಸರನ್ನು ನಾಳಿನ ವಿಡಿಯೋದಲ್ಲಿ ಹೇಳ್ತೇನೆ. ಬನ್ನಿ, ಈಗ ಈ ಶಕ್ತಿಶಾಲಿ ಜಟಾಯುಕೃತ ಶ್ರೀರಾಮ ಮಂತ್ರವನ್ನು 108 ಬಾರಿ ಭಕ್ತಿಯಿಂದ ಕೇಳುವ. ಅದಕ್ಕಿಂತ ಮುಂಚೆ ಜೈ ಶ್ರೀರಾಮ ಎಂದು ಕಮೆಂಟ್ ಮಾಡಿ. ಚಾನಲಿಗೆ ಹೊಸಬ್ರಾಗಿದ್ರೆ ಚಾನಲನ್ನು ಸಬ್ಸ್ಕ್ರೈಬ್ ಮಾಡಿ, ಹತ್ತಿರ ಇರುವ ಬೆಲ್ ಬಟನ್ ಪ್ರೆಸ್ ಮಾಡಿ, ಆಲ್ ಅನ್ನುವ ಆಪ್ಷನ್ ಅನ್ನು ಸೆಲೆಕ್ಟ್ ಮಾಡಿ. ಭವ ವಿಪಿನ ದವಾಗ್ನಿ ನಾಮಧೇಯಂ ಭವಮುಖ ದೈವತ ದೈವತಂ ದಯಾಲುಂ ಧನುಜಪತಿ ಸಹಸ್ರಕೋಟಿನಾಶಂ ರವಿತನಯಾ ಸದೃಶಂ ಹರಿಂ ಪ್ರಪದ್ಯೆ. ಭವ ವಿಪಿನ ದವಾಗ್ನಿ ನಾಮಧೇಯಂ ಭವಮುಖ ದೈವತ ದೈವತಂ ದಯಾಲುಂ ಧನುಜಪತಿ ಸಹಸ್ರಕೋಟಿನಾಶಂ ರವಿತನಯಾ ಸದೃಶಂ ಹರಿಂ ಪ್ರಪದ್ಯೆ. ಭವ ವಿಪಿನ ದವಾಗ್ನಿ ನಾಮಧೇಯಂ ಭವಮುಖ ದೈವತ ದೈವತಂ ದಯಾಲುಂ ಧನುಜಪತಿ ಸಹಸ್ರಕೋಟಿನಾಶಂ ರವಿತನಯಾ ಸದೃಶಂ ಹರಿಂ ಪ್ರಪದ್ಯೆ. ಭವ ವಿಪಿನ ದವಾಗ್ನಿ ನಾಮಧೇಯಂ ಭವಮುಖ ದೈವತ ದೈವತಂ ದಯಾಲುಂ ಧನುಜಪತಿ ಸಹಸ್ರಕೋಟಿನಾಶಂ ರವಿತನಯಾ ಸದೃಶಂ ಹರಿಂ ಪ್ರಪದ್ಯೆ. ಭವ ವಿಪಿನ ದವಾಗ್ನಿ ನಾಮಧೇಯಂ ಭವಮುಖ ದೈವತ ದೈವತಂ ದಯಾಲುಂ ಧನುಜಪತಿ ಸಹಸ್ರಕೋಟಿನಾಶಂ ರವಿತನಯಾ ಸದೃಶಂ ಹರಿಂ ಪ್ರಪದ್ಯೆ. ಭವ ವಿಪಿನ ದವಾಗ್ನಿ ನಾಮಧೇಯಂ ಭವಮುಖ ದೈವತ ದೈವತಂ ದಯಾಲುಂ ಧನುಜಪತಿ ಸಹಸ್ರಕೋಟಿನಾಶಂ ರವಿತನಯಾ ಸದೃಶಂ ಹರಿಂ ಪ್ರಪದ್ಯೆ. भवविपिनदवाग्निनामधेयं भवमुखदैवतदैवतं दयालुं दनुजपतिसहस्रकोटिनाशं रवितनया सदृशं हरिं प्रपद्ये। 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 भवविपिनदवाग्निनामधेयं। भवमुखदैवतदैवतं दयालुं दनुजपतिसहस्रकोटिनाशं रवितनया सदृशं हरिं प्रपद्ये। भवविपिनदवाग्निनामधेयं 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 भवमुखदैवतदैवतं दयालुं। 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 दनुजपतिसहस्रकोटिनाशं रवितनया सदृशं हरिं प्रपद्ये।